सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं काचित् मूषिका ग्रामे न्यवसत्। अयं ग्रामः नगरात् नातिदूरे काननस्य समीपे आसीत्। तत्र एकस्य कृषकस्य अन्नादीनां भाण्डारस्य निकटे एव तस्याः शोभनं गभीरं च बिलमासीत्। अतः तस्याः जीवनं सुखमयम् आसीत्। किन्तु दुःखस्य विषयः नाम कश्चन धूर्तः बिडालः काननात् आगत्य तस्याः शिशून् भक्षयति स्म। अनेन सा वराकी सर्वथा खिन्नमानसा जाता। अथ एकदा सा पतिम् अवदत्, आर्य, मया बहुवारम् उक्तम् अस्य गृहस्य परित्यागं करवाम इति, परम् अन्नलोभेन भवता तत् न अङ्गीकृतम्। यदि अत्र इतोपि अधिककालं वासं कुर्याम तर्हि अस्माकं दुर्गतिः भवेत्। एतद् गृहं परित्यज्य अन्यत्र वसाम इति। भोः, अलं चिन्तया, एतस्याः समस्यायाः निवारणाय कमपि उपायं चिन्तयाम। त्वं धैर्यच्युतान् मा भव इति उक्त्वा तां कष्टेन समाधाय सः मूषकः बहुधा अचिन्तयत्। किं करोमि, कथं वनबिडालस्य मारणं भवेत् इति। तदवसरे कश्चन उपायः अस्फुरत्। सः सहर्षं स्वस्य उपायं पत्नीम् अकथयत्। अनन्तरदिने सः वनबिडालस्य निवासं प्रति प्रस्थितः। हस्तयोः कण्टकं नीत्वा सः बिडालस्य शायिकासन्निकटे एव निलीनः अभवत्। मध्याह्नवेला समागता। विश्रामाय गृहम् आगतः बिडालः यावत् विश्रामार्थं सुखदायिन्यां घासनिर्मितायां शय्यायां शयितः तावता तेन मूषकस्य गन्धः सम्प्राप्तः। अत्र मूषकस्य गन्धः कथम् आयाति? अत्र तु स्वप्नेऽपि मूषकाः आगन्तुं न शक्नुवन्ति। अद्य मया आप्रभातात् बहवो मूषकाः भक्षिताः। अनेन मम नासिकायां प्रविष्टः स्यात् मूषकाणां गन्धः इति विचार्य सः निश्चिन्तः भूत्वा सुखनिद्रां सम्प्राप्तवान्। यावत् बिडालस्य निद्राभङ्गः भवेत् ततः पूर्वमेव मूषकः सावधानतया अग्रे गत्वा तस्य नेत्रद्वयमपि कण्टकेन अविध्यत्। तेन बिडालः अन्धः अभवत्। एतत् अवलोक्य मूषकः प्रसन्नः सन् गृहं प्रति प्राचलत्। गृहम् आगतः सः अहं विजयं प्राप्य आगतोऽस्मि इति सहर्षम् अवदत्। इदं श्रुत्वा सर्वे मूषकाः प्रसन्नाः सञ्जाताः।